मैं बाद में एवं तत् रामायणे भागवते इत्यादि सर्वत्र दृश्यते। आरंभे उपक्रमरूपेण के विषयाः अत्र भवन्ति इति वदन्ति। अन्ते पुनः किं प्रवृत्तं तत्सर्वं वदन्ति केनापि निमित्तेन। तत्र रामायणे निमित्तमस्ति पुष्पकारूढां सीतां श्रीरामः सर्वं दर्शयति कथयति। सीते पश्य, अत्र रावणो हतः, अत्र युद्धं जातम्, एषः समुद्रः, इयं लङ्का, अत्रैव वानरैः सेतुः निर्मितः, इदं रामेश्वरक्षेत्रं यत्र अस्माभिः महादेवः पूजितः। एवम् अयोध्या पर्यन्तं देशान् दर्शयति, वृत्तान्तान् श्रावयति। भागवते अपि द्वादशस्कन्धस्य द्वादशोऽध्यायः द्वादशस्कन्धार्थनिरूपणात्मकः। यत्र प्रथमस्कन्ध प्रथमाध्यायतः के विषयाः अत्र अस्माभिः पठिताः ते सर्वे शुकः पुनः एकवारं वदति। शौनकादयः तत्सर्वं शृण्वन्ति। तथा अस्माभिः यत् प्रायः मासचतुष्टये आरम्भः कदा आसीत् नारायणीयस्य? आरम्भतिथिं कोऽपि स्मरति वा? विनायकचतुर्थी वामनद्वादशी श्रवणनक्षत्रे। अस्तु, तर्हि वामनद्वादश्यां श्रवणे आरब्धं नारायणीयं भवद्भिः सर्वैः अत्यन्तं श्रद्धया परिश्रमेण उत्साहेन अधीतं, गीतं, श्रुतं, श्रावितं, चिन्तितं, मननं कृतं। भगवान् च तोषितः, श्रीकृष्णः तोषितः। इदानीम् अद्य पुनः एकवारं विहङ्गमावलोकनमिव सिंहावलोकनमिव सर्वे मिलित्वा अग्रे किं करिष्यामः, ततश्च पूर्वं किं साधितं तद्विषये किञ्चित् मिलित्वा नारायणीयस्य पठनं पारायणं भवतु इति। तत्र पवनः कानिचन दशकानि सूचितवान्। किञ्च यत् भवन्तः सर्वे इच्छन्ति, यत् पठितुं श्रावितुम् इच्छन्ति तत् पठन्तु, वयं सर्वे पठामः। आदौ किं दशकं पठनीयमिति वदन्तु, तथा पठामः। अष्टात्रिंशं दशकं श्रीकृष्णावतारवर्णनम्। अष्टात्रिंशत् चैप्टर अंडी श्रीकृष्णावतारवर्णनम् आरम्भं करोतु। ओम गणेशाय नमस्तुभ्यं हेरम्बाय कदन्तिने स्वामिनवासने नित्यं ब्रह्मणस्पते नमः। नमस्ते शारदे देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यादानं प्रदेहि मे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः।
ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो हाँ। ब्रह्मण्यः पुण्डरीकाक्षो ब्रह्मण्यो विष्णुरच्युतः। ओम श्रीकृष्णावतारवर्णनम्। आनन्दरूप भगवन्नैते प्रकारे प्राप्ते प्रतीक्त भवतङ्गनीयमैः कान्तिप्रजैव घनाभनैत्या आवृण्वती विरुचे किल वर्षवेदः आशासुशीतलकरासुभयोगैः आशासिताप्तिविवशेषु सज्जनेषु नैषा करोदयविधौ निशिमध्यमायताम् क्लेशापहस्त्रिजगतां परिहाविरासीः बाल्यस्पृशादिवपुषा तदुषा विभूतिः उद्यत्किरीटकटकाङ्गदहारहासा शङ्खारिवारि जगता परिभासितेन मेघासितेन परिवेशितसूतिगेः वक्षस्थली सुखनिलीन विलासि लक्ष्मी मन्दाक्षलक्षितकटाक्ष विमोक्षभेदैः तन्मन्दिरस्य फलकं सकृतामलक्ष्मीम् उन्मार्जयन्निव विवेचितमासुदेवा शौरिस्तुतीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्षणिजेक्षणाभ्याम् आनन्दबाष्पपुलकोद्गमगद्गदाग्रः तुष्टावदृष्टिमकरन्दसम्भवन्तम् देव प्रसीद परपूरुषतापवल्ली निर्लूनतात्रसमनेत्रकलाविलासिन् खेदानपाकुरु कृपा गुरुभिक्कटाक्षैः इत्यादि तेन मुदितेन चिरं मतोः मात्रा च नेत्रसलिलाश्रुतगात्रवल्या स्तोत्रैरभिष्कृतगुणकरुणालयस्त्वम् प्राचीनजन्मयुगलं प्रतिकोद्यताभ्याम् मातुर्गिरादधिकमानुषबालवेषम् त्वत्प्रेरितस्तदनुनन्दतनूजयाते यत्स्यासमारचयितुं स विशूरसूनुः त्वां हस्तयोरधिकचित्तविधार्यमार्गैः अम्भोरुहस्तकलहंसकिशोररम्यम् जाता तदा पशुपसद्मनियोगनिद्रा निद्रा विमुद्रितमथाकृतपौरलोकम् सप्रेरणात्मिमिह चित्रमचेतनैर्यत् द्वारे स्वयं व्यघटि सङ्घटितैस्कुराढम् शेषेण भूरि फणवारिकवारिणः स्वैरं प्रदर्शितपथो मणिदीपिकेन त्वां धारयन् स खलु धन्यतमप्रतस्थे सोऽयं त्वमीश मम नाशय रोगवेगा। इति कृष्णावतारवर्णनं कृष्णस्य गोकुलनयनवर्णनं च 38 दशकम्। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव प्रद्युम्न दामोदर विश्वनाथ मुकुंद विष्णु भगवन् नमस्ते। ओम ऐ सर्वमुरारे पाणिजामुच्चारैः किमपि भवन भागान् भूषयन्तौ भवन्तौ
चरितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जा श्रवणकुतुकभाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्तामुद्विषद्दन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्तज्ञालकट्टङ्कणान्तौ मतिमहरतमुच्चैः पश्यतां विश्वनूनाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि द्रुतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विदधाते कौतुकं वासुदेव द्रुतगतिषु पतन्तावुत्थितौ रिक्तपङ्क्तौ गिरिमुनिगिरपङ्क्तैः सस्मितं वन्द्यमानौ द्रुतमथ जननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरक्तौ द्राह्युवां चुम्बितौ च सुरकुचभरमङ्के धारयन्ती भवन्तम् करलमतियशोदा स्तन्यदा धन्यधन्या कपटपशुपमध्ये मुक्त आसां पुरन्ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष तदनुचरणचारी तारकैः साकमानात् निलयकतिषु खेलन् बालचापल्यशाली पवनशुकविडालान् वत्सकांशानुधावन् कथमपि कृतहासैर्गोपकैर्वारितोऽभूत् हरहरसहितस्त्वं यत्र यत्रोपयातो विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्या मुहुरत्यम्बाकुला नित्यमासन् प्रलीनवनुनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यम् सदययुवतिलोकैरर्पितं सद्विरश्नन् क्वचन नवविपक्वं दुग्धमप्याभिदस्त्यम् मम खलु बलिकेः याचकं जातमास्ताम् इह पुनरबलाम् कृतो नैव कुर्वे इति विहितमपि किं देव सन्त्यज्ययाश्रमम् तदिभृतमहरस्त्वं चारुप्राचोरणेन तदधिभृतमूर्ते घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यदास्त्वम् स मम शमय रोगान् वातगेहादिनाथ शाखाग्रेथ विधुं विलोक्य फलमित्यम्बां च तातं मुहुः सम्प्रार्थ्याय तदा तदीयवचसा प्रोयुक्तबाहौ त्वयि चित्रं देव शशीसते करमगा किं ब्रूमहे ज्योतिर्मण्डलपूरिताखिलवपुः प्रागाव्याट् किं बतेदमिति सम्भ्रमभाजनेन ब्रह्मार्णवे क्षणमं परिमज्यतातम् मायां पुनस्तनयमोहमयीं वितन्वन्
आनंद चिन्मय जगन्मय पाहि रोगात्। कृष्णस्य बालक्रीडावर्णनं पञ्चचत्वारिंशं पुण्डरीकां बालकृष्ण की जय। गुरुजी तमीगे वस्तिना ముందు ముందు వస్తే వెనక వచ్చిన వాళ్ళకి కొంచెం కొంచెం పైన కూర్చోండి. పవన్ అది చూడు, అది చూడు. రండి తర్వాత వస్తున్న వాళ్ళకి అవుతుంది ఇక్కడే ఉంది కదా. नारायण इदानीं 46 अग्रिमं विश्वरूपदर्शनम् एकवारं वक्ष्यते वाचयति। अयि देव पुरा किल त्वयि स्वयमुत्थानशयेस्तनन्दये। अयि देव पुरा किल त्वयि स्वयमुत्थानशयेस्तनन्दये। अभिगुण्भणतो व्यपावृते अजरी विश्वनतस्पन्दवी। पुनरप्यसबालकैः समं त्वयि लीलानिरते जगत्पते। फलसञ्चय वञ्चन क्रुद्धा भोजनं हरिते प्रलयावधौ विभो शीतोयादि समस्तभक्षिणः। मृदुपाषणतो रुजा भवेत् इति भावना अयुर्विनयात्मकत्वया किमुत्साहभक्षिता इति मातृगिरं चिरं विभो विदधां त्वं प्रतिजज्ञिषेहसन्। हरिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्सितो मुखं विकसत्पद्मनिभं व्यदारयः। अभिरुल्लवदर्शनोत्सुका जननीं तां बहुतर्पयन्निव। पृथिवीमिखिलं न केवलं भुवनान्यप्यखिलन्यदीदृशः। कुवचिद्वनमम्बुधिः क्वचित् क्वचिदभ्रं कुवचिद्रसातलं। मनुजादनुजा क्वचित् सुरा ददृशे किं न तदात्मदानने। कलशाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनं। स्वपुरस्य निजार्भकात्मकं अतिधात्वान्यददर्श सामुखे। विकसद्भुवने मुखोदरे ननुभूयोऽपि तथा विधाननः। अनया स्फुटवीक्षितो भवान् अनगस्थां जगतां गतातनोत्। द्रुततत्त्वधियन्तराक्षणं जननीं तां प्रणयेन मोहयन्। स्तनमं बदिशेद्युहासजन् भगवन्नद्भुतबाल पाहि माम्। गोवर्धनोद्धारणवर्णं द्विषष्टितमः। ॐ ददृशिरे किल तत्क्षणमक्षतः तनितदृम्बितकम्पितदिक्तटाः। सुषमया भवदङ्गतुलां जटा रजपदोपरि वारिधतास्त्वया। विपुलकरकमिश्रैस्तोयधारान्निपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने। कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजित शृण्वन् मा विधीतेत्यभाणी।
कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्नः को नुपः संशयोऽस्मिन् इति सहसि भगवतीदेव गोपद्धनाद्रिं त्वरितमुदनुतो भारतोऽद्याम् करनुगिरिवरस्य प्रोद्धुतस्यास्य तावत् सिकति न बुद्धिदेशे दूरतो पारितापे हरिकर परिमिश्रान् वेणुगोपानहस्तात् उपनिदधतपद्मेन शैलम् भवति विद्रुतशैले बालिका निर्भयस्यै आविर्हितविलासं केलियापातिलोले सविधमिनितधेनुरेकहस्तेन कण्डुः यदि सति पशुपालास्तोषमैषन्त सर्वे अतिमहान् गिरिरेष तु वामके करसरोरुहितं धरते चिरम् किमिदमद्भुतमद्रिबलं विति वदवलोकिभिराकधिकोपकैः अहमधार्यमनुष्यपटो गिरम् यतिरपामुरसा भवलोकयेत् इति हरिस्त्वयि बद्धविदर्भणो दिवससप्तकमुग्रमश्रयत् अचलति त्वयि देव पदापदम् त्वयिक सर्वजने च घनोत्करे अपहृते मरुतां पतिः स्वदधिकङ्गिकधी समुपाद्रवत् श्रममुपेयुषि वर्षभरे तदा पशुपधेनुकुले च विनिर्गते भुवि विभो समुपाहितभूधरः मृगैः पशुपैः परिवेदिषे धरणिमेव पुरा धृतमानसि क्षितिधरोद्धरणे तव कश्रमः इति मुखस्य दशैः कमलापते गुरुपुरालय पालय मां ददात् गोवर्धन धरणि कृष्ण की जय। 69 ರಾಸಕ್ರೀಡೆ ವರ್ಣ ಗುರುಜಿ ಗುರುಜಿ ಮೊದಲಿಗೆ ಶ್ಲೋಕ ಪ್ರಥಮ ಶ್ಲೋಕ ಭಾಷೆ अष्टषष्टि नव एकोनसत्तर वो उसने बताया जी को उसने बताया मेरी क्या 69 గురు చెప్తున్నారు 68 గారి ఇష్టం 68 మీ ఇష్టం అది కూడా అది అది లేదు అని నేను नारायण नारायण वंदे नंदव्रज स्त्रीणाम वंदे नंदव्रजौ स्त्री वंदे नंदव्रज स्त्रीणाम नंदव्रज स्त्रीणाम पादरेणु पादरेणु अभीक्ष्णशः अभीक्ष्णशः यासाम यासां हरिकथोद्गीतम् पुनाति भुवनत्रयम् ఈ మాట కంస సంహారం అయింది. కృష్ణ బలరాముడు ఇద్దరు ఉపనయనం చేసి ఉజ్జయిని వెళ్ళి వచ్చారు. నేను తెలుగు మాట్లాడే కష్టం ముందు. తదా कृष्णः गृहे अस्ति, मातुः समीपे अस्ति. अत्यन्तं प्रेम्णा सा देवकी प्रतिनित्यं भोजयति. वसुदेवः अत्यन्तं वात्सल्येन
तयोः पालनं करोति, किञ्च तथापि कृष्णः अप्रसन्नः, मनसि खिन्नः, विषण्णः। केऽपि न जानन्ति कः क्लेशः अत्र। इतः पूर्वं तु गोपालानां गृहे वर्धितः, इदानीं तु राजकुमारः, राजप्रासादे अस्ति, सेवकाः सन्ति, सर्वाणि सुखानि सन्ति, सेवकाः सन्ति, सर्वमस्ति, तथापि एषः खिन्नः। किं कारणं? माता न जानाति, पिता न जानाति, अग्रजः न जानाति, कः जानीयात्? तदा सर्वे मिलित्वा ओहो अस्य अन्तरङ्गसखा अस्ति उद्धवः, उद्धवः जानीयात्, तं पृच्छामि। तर्हि एते सर्वे उद्धवं पृच्छन्ति, किं रे उद्धव, तव सखा खलु कृष्णः, सः एकान्ते रोदिति प्रसन्नः नास्ति, अत्र किं तस्य सुखं नास्ति, किं तस्य प्रतिकूलता, त्वं जानासि वा? वद। अहमपि न जानामि। अस्तु, अहं प्रयत्नं करोमि। अनन्तरम् उद्धवः कृष्णेन सह एकान्ते यमुनातटे सायङ्कालसमये विहरन् आगते। तदानीं कृष्णः सर्वं वदति। वृन्दावने गोपिकाभिः कथं मम वेणुनादं श्रुत्वा ताः प्रेम अकुर्वन्, अनन्तरं मत्प्राप्तये कात्यायनी व्रतम् आचरितवन्तः। तत्र व्रतदोष निवृत्तये वस्त्रापहरणम् अहं कृतवान्। तासां सङ्कल्पः मया सह क्रीडनीयमिति। तदर्थं शरदि तत्र रासः अभवत्। तदनन्तरं तासां प्रेम प्रतिक्षणं वर्धमानमेव। किञ्च हठात् अकस्मात् ताः सर्वाः विहाय अहं मथुराम् आगतवान्। इदानीं तासां स्थितिः तत्र कीदृशी अहं जानामि। मद्विरहे तासां स्थितिः ईषदपि सम्यक् न भवेत्। अहम् उक्तवान् अहं पुनः आगमिष्यामि, कार्यं समाप्य पुनः वयं यथा पूर्वं क्रीडामः इति। किञ्च त्वं पश्यसि खलु अत्र राजकार्यं बहूनि कार्याणि सन्ति, एतत् सर्वं विहाय इदानीं पुनः वृन्दावनं गन्तुम् अवकाशः नास्ति। तासां स्मरणकारणेनैव, तासां प्रेम स्मरन् अहं दुःखितो भवामि, खिन्नो भवामि। कथं मात्रे वदामि, कथं पित्रे वदामि। तौ अत्यन्तं वात्सल्येन मम पालनं कुरुतः सत्यं, किञ्च तथापि मम मनसि खेदः गोपीनां वियोगः। ओहो, तर्हि उपायः कः? उद्धवः तदानीं बहु वेदान्तादिकं वदति। किं रे, भवान् शास्त्राणि जानाति, वेदाध्ययनं कृतवान् उज्जयिनीं गत्वा, इदानीं भवान् राजपुत्रः, गोपिकानां कथाः स्मरसि वा? अरे बाल्यक्रीडाः बाल्यक्रीडाः, इदानीं भवान् युवकः, विस्मरतु सर्वं। तत्र किमस्ति? अहं बहु प्रयते, किञ्च विस्मर्तुं न शक्नोमि। किं करोतु? एवं वा? तर्हि भवान् एव किञ्चित् साहाय्यं करोति वा? किं कर्तव्यं वदतु, अहं करोमि। मम सन्देशान् एकवारं तत्र गत्वा श्रावयतु, तेन ताः किञ्चित् प्रसन्नाः भवेयुः। ततश्च
तासां वृत्तान्तं मां वदतु, तेन अहं किञ्चित् स्थिरो भवामि, अन्यथा मम अन्तःकरणात् कदापि तासां गमनं न शक्यम्। ओहो, एवमस्ति वा? किं रे भवान् राजकुमार, लोकस्त्रीणां विषये एवं तव प्रेम? अत्र मथुरायां राजकन्याः न सन्ति वा? तरुण्याः न सन्ति वा? किमेतत्? किं वा रे, अहं न जानामि, किञ्च मम स्थितिः एवं। यद्वा भवतु, मम कार्यमेकं करोतु। अस्तु, कृष्णः किमपि लिखित्वा उक्त्वा प्रेषितवान् उद्धवम्। उद्धवः अस्तु अहं तत्र गच्छामि, भवत्सन्देशान् प्रदास्यामि, तैः सह ताभिः सह वार्तालापं करोमि, पुनः आगमिष्यामि झटिति। अस्तु, त्वं मम सखा बहिश्चरः प्राणः, अतः अहं विश्वसिमि। त्वं यत् करोषि तद् युक्तमेव भवति, अवश्यं गच्छ। अहं तव प्रतीक्षां कुर्वन् अत्र भवामि तावत्पर्यन्तम्। अस्तु, एवं विषयो जातः। अपरस्मिन् दिने प्रातरेव उद्धवः वृन्दावनं गच्छति। तदानीम् उद्धवेन तत्र यद् अनुभूतं, यत् श्रुतं, यत् दृष्टं, तासां प्रेम, तासां भक्तिः, तासां विरह वेदनाः, तासां कृष्णलीला स्मरणं, सर्वत्र श्रीकृष्ण दर्शनं, तत्सर्वम् अनुभूय वेदाः, शास्त्राणि, विज्ञानं, राजकीयं सर्वं विस्मरति उद्धवः। दिनद्वयाभ्यन्तरे अहं प्रत्यागमिष्यामि उक्त्वा गतवान् सः, षण्मासपर्यन्तं तत्रैव, षण्मासपर्यन्तं तत्रैव गन्तुम् अशक्तः। तदानीम् अन्ततो गत्वा कथञ्चित् अहं सेवकः, दूतः, मित्रकार्यं कर्तुम् अहमत्र उपस्थितः, मया गन्तव्यम्, एतासां अधिककालं यदि अहं स्थास्यामि ममापि स्थितिः एवमेव भवेत् यथा कृष्णस्य अस्ति। अत्यन्तं कष्टेन उद्धवः ततः गमनसमये यदा सः वृन्दावनात् प्रतिगच्छन् अस्ति तदा एवं वदति, वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णशः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम्। किमस्ति वेदान्तेषु, किमस्ति सन्यासेन, किमस्ति त्यागेन, किमस्ति वैराग्यादिभिः, यत् सर्ववेदशास्त्रसारं, सर्वधर्म यज्ञ अनुष्ठान तपादिसारं, तत्सर्वं तु एताः जीवन्ति। इतोपि विशिष्टम्, इतोपि उन्नतम्, इतोपि सुन्दरम् अन्यत् किमपि अस्ति वा शास्त्रसारम्? अतः एतावत्पर्यन्तम् अहम् अज्ञः, मूर्खः एव जीवनं यापितवान्। इदानीं मया ज्ञातं प्रेम नाम किं, वेदार्थः कः, शास्त्रतात्पर्यं किम्। अतः सः वदति, वन्दनीयाः कृष्णः नास्ति, वन्दनीयाः सन्ति गोपिकाः। अतः वदति, वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णश। पादवन्दनमपि न, पादरेणूनां वन्दनम्। यतः एतासां यत् हरिकथा गानं, तेन स्वनत्रयं पूतं भवति, पवित्रं भवति। अतः एषः श्लोकः अत्यन्तं महत्वपूर्णः। भागवतसारं, समग्र सम्पूर्ण जीवनसारं, सर्ववेदान्तसारम् इति कथने अपि अतिशयोक्तिः नास्ति।
सः वदति अग्रे आसामहो चरणरेणु जुषामहो स्यां वृन्दावने किमपि गुल्मरतौषधीनाम् यदि मया पुनः भूतले आगन्तव्यं भवेत् जन्म गृहीतव्यं भवेत् अहं तु तावान् पुण्यात्मा नास्मि येन अहं पुनः मनुष्ययोनौ भवामि किञ्च भगवन्तम् अहं प्रार्थये यत्र गोपिकाः सञ्चरन्ति तत्र यमुनापुलिनेषु वृन्दावने गोकुले किमपि गुल्म किमपि गुल्म नाम यत्र लघु लघु पुष्पवृक्षाः भवन्ति लताः इंग्लिश मध्ये तु एकमेव पदं भवति किञ्च संस्कृते बहूनि विभिन्नानि पदानि भवन्ति गुल्म नाम गुच्छ इति लताः एवम् अथवा कश्चन कीटकः कश्चन पक्षी येन केनापि रूपेण वा भवेत् किञ्च अहं वृन्दावने पुनः जन्म इच्छामि यतः गोपिकानां पादरेणुभिः अहम् आत्मानं पावयामि अत एव आद्यः गुरुः आद्यः भक्तः नारदः सोऽपि भक्तिसूत्रेषु वदति भक्तिलक्षणं कथितम् आदौ किं सा तु परमप्रेमरूपा भक्तिः नाम किं परमप्रेमरूपा तस्य उदाहरणं किं प्रह्लादः नास्ति ध्रुवः नास्ति बलिः नास्ति हनुमान् नास्ति स्वतः स्वयं नास्ति सनकादयः न सन्ति यथा व्रजगोपिकानाम् अतः तासां स्मरणं कृत्वा वयम् अग्रे गच्छामः तर्हि ताभिः कृष्णविरह समये कार्तिकपूर्णिमायां शरदि वृन्दावने यमुनापुलिनेषु यद् गीतं गोपी गीतमिति यत् प्रसिद्धं यत् सर्व वाङ्मयसारभूतं तस्य नारायणीयं वयं पश्यामः तव विलोकनात् कृष्ण गोपिका जनाः तव विलोकनात् कृष्ण गोपिका जना कृष्ण पंकजे क्षण कृष्ण पयोधरे कृष्ण संहिताय समृता कृष्ण तव विभोपरा कृष्ण कोमलं भुजं निजगणान्तरे कृष्ण पर्यवेष्टयत् करसमुद्गतं कृष्ण प्राणमारुतं प्रतिनिरुद्धति कृष्ण पतिरशुला अपगतकृपा कृष्ण कापि कामिनी मुखाम्बुजा कृष्ण पूगचर्वितम् कृष्ण पत्रपङ्कजे निदधति कथा कृष्ण पूर्णकामताम् विवरणो वने कृष्ण संविहाय माम् आगतोऽसिता कृष्ण स्पृशे इति सरोषया कृष्ण तावदेकया सजललोचनं कृष्ण वीक्षितो भवान् मुदाकुलैः कृष्ण वल्लभी जनैः समुपागतो कृष्णायां केतके ऋतुराम्बरैः कृष्ण कल्पितासने सुरे कृष्ण पर्यशोभता विधा कृपा कृष्ण केति सर्वतो हृदयोदया कृष्ण केचिदाश्रिते
हरिजुषा कृष्ण मातृकेशवी अभिहितो भवान् कृष्ण वल्लवी जनैः हरिकुमारिका रवेणैव शङ्क्यता कठिनता मयि हरे प्रेम कातरे मयि चेतसो रदेवोऽनुवृत्तये कृतमिदं मया रदे मयेति उच मया इति उच मयेति कृतमिदं मयेति रुचिवान् भवान् कृष्णो जीववल्लभा प्रियतमो जनो कृष्णे दृशो कृष्ण यदि रम्यतां रम्ययामिनीषु यामिनीषु अनुपरोधमिति कृष्ण अनुपरोध्यमिति आलपो विभो कृष्ण अनुपरोधमिति अनुपरोधमिति आलपो विभो इति गिराधिकं कृष्ण मोदमेदुरैः कृष्ण रजवधूजनैः कृष्ण साकमारमन् कौतुको कृष्ण रासखेलने गुरुपुरीपते कृष्ण पाहि मां गदा Yeah. राधिकारमण कृष्ण की जय जय. Not right? Yeah. Double check the audios. Yeah. Do you want the speakers to be from here? Yes, if possible. Yeah, then that I'll should turn just on the be. video. Yeah, go ahead, please. I think it should just be this. నెక్స్ట్ వెయిట్ చేద్దాం గురుగారి కోసం చేద్దామా నేను ఇంకొకటి పెట్టాను రాసక్రీడ వాడిన ఒకటే కదా లాస్ట్ చెప్పండి పించికా వితతి సంచలన్ మకర కుండలం వెయిట్ చేద్దాం గురుగారి కోసం కావాలంటే Should be. This is the volume. Okay. Thank you. Yeah. तावदेव कृतमण्डले कलितपञ्चुरीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले सपरिमण्डले अन्तरा सकलसुन्दरी युगलमिक्तिरारमण सञ्चरन् मञ्जुलाम्बरनुरासकेलिमयि कञ्चनाभसमुपाददा वासुदेव तव भासमानविहलासकेलिरससौरभम् दूरतोऽपि खलु नारदागरितमागलह्य कुतुकाकुला वेशभूषणविलासपेशलविलासिनी च ततमावृता नागतो युगपदागता वियतिवेगतो हसुरमण्डली वेणुनादकृततानदानकलगानरागवति योजना लोभनीय मृदुपादपातकृतताडमेलन मनोहरम् पाणिसङ्क्वलितकङ्कणं च मुहुरं सलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजतलासकेलिरसडम्बरम् श्रद्धया विरचितानुगानकृततालताल मधुरस्वरे नर्तने
विसाङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुर्व्यषद्गिरिशताकुलम् चिन्मये परिनिलीयमाननिवसम्भुमोहसमकुलम् स्विन्नसन्नतनुवल्लरिगतनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव साधिभारमुकुलेक्षणा काचिदाचलितकुन्तला नवपटिरसानसौरभम् वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरुकुलकाङ्कुरा कापि घण्टभुवि सन्निधाय निजकण्ठमाकुलितकुण्डलम् पुण्यपूरनिधिरन्वभावतव प्रचर्वितरसामृतम् इन्दिराविभूतिमन्दिरम् भुवनसुन्दरम् किनटनान्तरे वामवाप्यदुरङ्गनापि पुनसम्मदोन्मदशान्तरम् गानमीशविरतं क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्मसम्मदरसाकुला सदसि केवलं न कृतज्ञना नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे ओदसीं निभुवनं विलाप्य विवृतिं समाप्य च ततो विभो केलि संहृदित निर्मलाङ्गनवकर्मलेश सुभगात्मना मन्मदा सहन चेतसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिरादलितमारवीरपरमोत्सवान् केलिभेद परिलोलिता विरतिलालिताभिरबलालिभिः स्वैरमीशननुसूरजापयसि चारुनामपि कृतिं यदा आननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे स्थूलसौरभमये विलेसितविलासिनी च कविमोहनम् कामिनीरितियामिनीषु खलु कामनीयकनिदेववान् पूर्णसम्मदरसानवं तमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुपानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहि माम् गुरुजी जनाः आगच्छन्तः सन्ति सर्वान् स्मृति अत्र अन्तिमम् समापयामि अग्रे पश्यामि तेजो अग्रे पश्यामि तेजो यतदरतरायामहीरोभनीयम् श्रीयुराप्यामिषोऽहं तराजवल्लरेद्यकैशोणवेशम् तारुण्यारम्भरम्यं परमसुरसः स्वादरोमाञ्चिताङ्गैः आवीतं नारदाख्यैर्विलसदुपनिषत्सुन्दरीमण्डलैश्च नीलाभं कुञ्चिताग्रं गहनामलतरं संयतं चारुपङ्क्त्या रत्नोक्तं साभिरामं फलैरमुदयच्छन्द्रकैर्विंशजालैः मन्दारस्रग्निवीतं तव वृषुतवरिभारमालोकयेमम् स्निग्धश्वेतोर्ध्वपुण्ड्रामपि च सुरलितं बालबालेन्दुवीथी
This one here? Nrityam No. Purnarika. Just airplane. Then I think log enough cable. I can move. Yeah. Yeah. Ekayukmam vihote Tadrakshayam vishalaruna kamaladalakara mamuktaram Karunyalokalila chishiramupanam chirikyatam mayyanade Uttungolasinaasam haripani ukra krola satyantapali Vyalola karna bhashanti tamakaramani kundalabhakmatikram Urmiratanta pansis surataruna sarachaya vibhadarantaha Priti prasyanti mandasmita madurataram patra mudvasatam me Bahudvandena ratmodvalam Big fans. Keep it there. Just casting. Oh yeah, that's good. No iron. Yes. शब्द ब्रह्मामृतैस्त्वं क्षीरभुवनैः स्त्रिञ्जमे कर्णवीधि ಅದು ಉಕ್ತ ಧಾನೆ ಅದು ಉಕ್ತ ಬ್ರಹ್ಮ ಅನ್ಮ್ಯೂಟ್ ಕರೋ ಅಂಗೆ ಪಂಚಾಕರಾಗೈ ಅತಿಶಯ ವಿಕಸತ್ ಸೌರಭ ಕೃಷ್ಣ ಲೋಕಂ Anam Ranam Purastan Samari Sabukkar Chayam Jadukayam Chakraputra Malodre Chadanke Nisheve Manjiram Manjanadai Rivaparajanam Shreya Vidyalapantam Padagram Bhranti Majjat Pranadajana Mano Mandarodhara Kurmam वयं नारायणीयस्य अन्तिमं श्लोकं शृण्वन्तः स्मः क्षणार्धे श्लोकं समाप्यते श्रीहरिमनुकलये मङ्गलामङ्गलीनां योगीन्द्राणां पतङ्गेश्वरविकसुमधुरं पुत्रिपादां निवासु भक्तानां कामवर्षद्युतरुतिसलयं नागते पादमूलम् नित्यं चित्तस्थितं मे पावनपुरपते कृष्णाज्ञसिन्धो कृपा निःशेषतापान् रक्षतु परमानन्दसन्दोहलक्ष्मी आज्ञात्वाते महत्त्वं यदि न विदलितं विश्वनाथकृष्णेवा स्तोत्रं कृष्ण इति कश्चन आगतो वा सः अपि होस्ट् करते हैं सुलागे अच्छा हो नमो नमः
कालदेशावधिज्ञा निर्मुक्तं नित्यमुक्तं गोपाल कृष्ण भगवान की जय। अस्पष्टं दृष्टमात्रे पुनरुत्कृष्टात्मकं ब्रह्म तत्त्वम् तस्तावद्भाति साक्षात् गुरुवदनकुले अन्तभाग्यं जनानाम् नारायणाय नमः सर्वेभ्यः श्रूयते वा? हरि ओम। आं श्रूयते महोदय। नमो नमः। नमः सर्वेभ्यः। अहं तत्र एकवारं वेदमूर्तिनः देवव्रतस्य प्रतीक्षां करोमि। तेषाम् आगमनात् परं वयम् आरभामहे। कृष्णा जी, आप अगर मेरी बात सुन रहे हैं तो आपको हमने को होस्ट बना दिया है, और एक बार जैसे ही आपकी महेश जी से बातें हो गई हो, देवव्रत जी से बातें हो गई हो, तो हम शुरू करेंगे। उनके आते ही हम उनकी प्रतीक्षा कर रहे हैं। यहाँ बे एरिया में अभी maybe, but whatever. Hopefully the kid does okay because the kidney was not involved. But the parents, that is like cheating, Now he did so much, then you should sacrifice him, and just take care of your kid, and